चौत्रं त्रिनेत्रं एतद्ध्याने सपुष्पलोत्राणि समर्पयामि। शाम्ब सदाशिवाय वैद्यनाथाय ओम नमः शिवाय नमः। ओम नमः शिवाय नमः। व्योम सहस्रशीर्षः पुरुषः सहस्राक्षः सहस्रपादो सभूमिकुं सर्वतस्मिदाजयशदशाङ्गुलं पुरुष एवेदकुं सर्वं च भूतं च भाव्यम् उतामृततशेषानो जदन्नेन तिरोहति तावानस्य महिमातो जायांश्च पुरुषः पादोश्च विश्वभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्ध्व उदयपुरुषः पादोशेह भवत् पुनः ततो विफाम्यक्रामत्सासनानसने अभि ततो विराड जायत विराजो अधिपुरुषः स जातो अत्यर्जत पश्चात् भूमिमथो पुरः तस्मात् सर्वभूतः संहृतं त्रिखदाजम् वसुंसाश्चक्रे वायव्यानारण्या ग्राम्याश्च जे तस्मात् सर्वभूतरिचः सामानि च गिरे छन्दाकुशि